ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಅಮಾವಾಸ್ಯೆಯ ಈ ದಿನ ಬ್ರಹ್ಮದೇವರೇ ಹೇಳಿರುವ ಈ ಶಕ್ತಿಶಾಲಿ ತಾಯಿಯ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಮಧ್ಯಾಹ್ನ ಹಾಗೂ ಸಂಜೆ ಕೇಳಿದ್ರೆ ಸಕಲ ಗ್ರಹಪೀಡೆ ಪೀಡೆ ದೂರವಾಗುತ್ತದೆ ಕಷ್ಟಗಳು ನಾಶವಾಗುತ್ತವೆ ಅಕಾಲ ಮೃತ್ಯುಕಂಟಕವಿದ್ರೆ ಅದು ಪರಿಹಾರವಾಗುತ್ತದೆ ದುಷ್ಟಶಕ್ತಿಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ ಹಾಗೂ ದಟ್ಟದರಿದ್ರತೆಯೂ ಪರಿಹಾರವಾಗುತ್ತದೆ ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಮಹಾಲಕ್ಷ್ಮಿತಾಯಿಯನ್ನು ಪ್ರಪ್ರಥಮ ಬಾರಿಗೆ ಪೂಜಿಸಿದವರು ಯಾರು ಎಂದು ತಿಳಿದುಕೊಳ್ಳೋಣ ಎಲ್ಲರಿಗಿಂತ ಮೊದಲು ಮಹಾಲಕ್ಷ್ಮೀ ತಾಯಿಯನ್ನು ಪೂಜಿಸಿದ್ದು ನಾರಾಯಣ ದೇವರು ಹೌದು ನಾರಾಯಣ ದೇವರು ಮಹಾಲಕ್ಷ್ಮೀ ತಾಯಿಯನ್ನು ವೈಕುಂಠದಲ್ಲಿ ಪೂಜಿಸಿದ್ದರು ನಾರಾಯಣ ದೇವರು ತಾಯಿಯನ್ನು ಮೂರು ಲೋಕಗಳಲ್ಲಿ ಪೌಷ ಚೈತ್ರ ಮತ್ತು ಭಾದ್ರಪದ ಮಾಸದ ಮಂಗಳವಾರದ ದಿನ ಪೂಜಿಸಿದರು ಈ ಚಿತ್ರ ನೋಡಿ ಈ ಚಿತ್ರದಲ್ಲಿ ನಾರಾಯಣ ದೇವರು ಮಹಾಲಕ್ಷ್ಮಿ ತಾಯಿಯ ಪಾದಸೇವೆ ಮಾಡುತ್ತಿದ್ದಾರೆ ನಾರಾಯಣ ದೇವರ ನಂತರ ಮಹಾಲಕ್ಷ್ಮಿ ತಾಯಿಯನ್ನು ಸ್ವಯಂಭುವ ಮನು ದೇವರು ಪೌಷ ಸಂಕ್ರಾಂತಿ ಎಂದು ಪೂಜಿಸಿದ್ದರು ಈ ದಿನವು ಮಂಗಳವಾರವೇ ನಂತರ ತಾಯಿಯನ್ನು ಇಂದ್ರದೇವರು ಮುನಿಗಳು ಋಷಿಗಳು ಮನುಷ್ಯರು ಗಂಧರ್ವರು ಮತ್ತು ನಾಗದೇವರು ಕೂಡ ಪೂಜಿಸಿದರು ಬ್ರಹ್ಮದೇವರು ಕೂಡ ಮಹಾಲಕ್ಷ್ಮಿ ತಾಯಿಯನ್ನು ಹದಿನೈದು ದಿನಗಳ ಕಾಲ ತ್ರಿಲೋಕದಲ್ಲಿ ಪೂಜಿಸಿದರು ಭಾದ್ರಪದ ಮಾಸದ ಎಂಟನೇ ದಿನದಿಂದ ಮುಂದಿನ ಹದಿನಾಲ್ಕು ದಿನಗಳ ಕಾಲ ಬ್ರಹ್ಮದೇವರು ತಾಯಿಯನ್ನು ಆರಾಧಿಸಿದ್ದರು ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಮಲ್ಲಿಕಾರ್ಜುನದಲ್ಲಿ ಮಲ್ಲಿಕಾ ಎಂದರೇನು ಅಂತ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ ಮಲ್ಲಿಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಮಧ್ಯಾಹ್ನ ಹಾಗೂ ಸಂಜೆ ಕೇಳಿ ಎಂದು ಹೇಳುತ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡೋಣ ಮಹಾಲಕ್ಷ್ಮಿ ತಾಯಿಯನ್ನು ಕುರಿತು ನಾರಾಯಣ ದೇವರು ಅಂದರೆ ವೆಂಕಟೇಶ್ವರ ದೇವರು ಎಷ್ಟು ವರ್ಷ ತಪಸ್ಸು ಮಾಡಿದರು ಎ ಹನ್ನೊಂದು ವರ್ಷ ಬಿ ಹನ್ನೆರಡು ವರ್ಷ ಸಿ ಹದಿನೂ ಎ ಹನ್ನೊಂದು ವರ್ಷ ಬಿ ಹನ್ನೆರಡು ವರ್ಷ ಸಿ ಹದಿಮೂರು ವರ್ಷ ಡಿ ಹದಿನಾಲ್ಕು ವರ್ಷ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಡಿನ ವೀಡಿಯೋದಲ್ಲಿ ಹೇಳುತ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಆಷಾಢ ಅಮಾವಾಸ್ಯೆ ಮಹಾಲಕ್ಷ್ಮಿ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳೋಣ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಮಹಾಲಕ್ಷ್ಮಿಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನು ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् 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 ॐ श्री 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 श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्रनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिज्ञनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदुजनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्रनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्रनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्रनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्रनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनम् दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्रनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् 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 ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्रनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् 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 ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदुनाशनम् श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्रनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्रनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ओ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री प्रशमनं श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री प्रशमनं श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्रनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्री श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्री प्रशमनं श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्रनाशनम् ॐ श्री प्रशमनं श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्रनाशनम् ॐ श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिघ्यनाशनम् ॐ श्री प्रशमनं श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम् ॐ श्री प्रशमनं श्रीग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्यनाशनम्